कराग्रे वस्ते लक्ष्मी, करमध्ये सरस्वती, करमूले तु गोविन्दः, प्रभाते कर दर्शनम्। समुद्रवसने देवी, पर्वतस्तनमण्डिते, विष्णुपत्नी नमस्तुभ्यं, पादस्पर्शं शमशमेव। गंगे च यमुने चैव गोदावरी सरस्वती, नर्मदे सिन्धु कावेरी, जले अस्मिन् सन्धिं कुरु। आदिदेव नमस्तुभ्यं, प्रसीद मम भास्कर, दिवाकर नमस्तुभ्यं, प्रभाकर नमस्तुते। शुभम करोति कल्याणम आरोग्यम धन संपदा, शत्रु बुद्धि विनाशाय दीप ज्योतिर नमस्तुते। गजाननम भूतगणादि सेवितम, कपित जम्बुफल चारु भक्षणम, उमासुतम शोक विनाशकारकम, नमामि विघ्नेश्वर पाद पंकजम। ब्रह्मा मुरारी त्रिपुरांतकारी, भानुशशि भूमिसुतो बुधश्च, गुरुश्च शुक्र शनि राहु केतव, सर्वे करा शांतिकरा भवन्तु। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा, गुरुः साक्षात् परब्रह्म, तस्मै श्री गुरुवे नमः। ओम सर्व मंगल मांगले शिवे सर्वार्थ साधिके, शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते। कर्पूर गौरम करुणावतारम, संसार सारम भुजगेन्द्रहारम, सदा वसंतम हृदयारविंदे, भवम भवानी सहितम नमामि। महालक्ष्मी नमस्तुभ्यं, नमस्तुभ्यं सुरेश्वरी, हरिप्रिय नमस्तुभ्यं, नमस्तुभ्यं दयानिधे। पद्मालय नमस्तुभ्यं, नमस्तुभ्यं च सर्वदे, सर्वभूत हितार्थाय वसुसृष्टिं सदा कुरु। शांताकारं भुजगशयनं पद्मनाभं सुरेशं, विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं, लक्ष्मीकान्तं कमलनयनं योगिविधिर्यान् गम्यं, वन्दे विष्णु भव्यहरं सर्वलोकैकनाथम्। ओम श्री कृष्णाय वासुदेवाय हरये परमात्मने, प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। लोकाभिरामं रणरंगधीरं, राजीवनेत्रं रघुवंशनाथं, कारुण्यरूपं करुणाकरन्तं, श्रीरामचन्द्रं शरणं प्रपद्ये। अतुलित बलधामं हेमशैलाभदेहं, धनुजवनकृशानुं ज्ञानी नामाग्रगण्यं, सकल गुण निधानं वानराणामधीशं, रघुपति प्रिय भक्तं वातजातं नमामि। तमेव माता च पिता तमेव, तमेव बन्धुश्च सखा तमेव, तमेव विद्या द्रविणं तमेव, तमेव सर्वं मम देवदेव। आदिदेव नमस्तुभ्यं, प्रसीद मम भास्करा, दिवाकर नमस्तुभ्यं, प्रभाकर नमोस्तुते। सप्ताश्वर रथमारूढ़ं प्रचंडं कश्यपात्मजं, श्वेतपदं धरं देवं, तं सूर्यं प्रणमाम्यहम्। लोहितं रथमारूढ़ं सर्वलोकपितामहं, महापापहरं देवं, तं सूर्यं प्रणमाम्यहम्। त्रैगुण्यश्च महाशूरं ब्रह्मा विष्णु महेश्वरं, महापापहरं देवं, तं सूर्यं प्रणमाम्यहम्। प्रहितं तेजः पुञ्ज च वायु आकाशमेव च, प्रभुतं सर्वलोकानां, तं सूर्यं प्रणमाम्यहम्। बन्धूकपुष्पसङ्काशं हारकुण्डलभूषितं, एकचक्रधरं देवं, तं सूर्यं प्रणमाम्यहम्। तं सूर्यं लोककर्तारं महातेजप्रदीपनं, महापापहरं देवं, तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं, महापापहरं देवं, तं सूर्यं प्रणमाम्यहम्। सूर्याष्टकं पठे नित्यं ग्रहपीडा प्रणाशनं,
अपुत्रो लभते पुत्रं दारिद्रो धनवान् भवेत् अमीशं मधुपानं च ये करोति रवेर्दिने सप्तजन्म भवेत् रोगी जन्म जन्म दरिद्रता स्त्री तैल मधुमासानि ये तजन्ति रवेर्दिने न व्याधि शोक दरिद्र्यं सूर्यलोकं च गच्छति तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम् समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम शमनाम इति तं प्रणमाम्यहम् येनान्तष्कृतो विश्वे सर्वेषां जीविनां परम् कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम् बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यशशास्ता सर्वजीविनां विश्वं च कलयत्येव यशस्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम् तपस्वी ब्रह्मनिष्ठो यः संयमी सन् जितेन्द्रिय जीवनं कर्म फलादः तं यमं प्रणमाम्यहम् स्वात्मारमश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम् यज्जनं ब्रह्मणोषेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परमं ब्रह्म तमीशं प्रणमाम्यहम् इत्युक्त्वा स च सावित्री प्रणमाम्यहं मुने यं स्तं शक्तिभजनं क्रमपाकमुवाचः इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमातस्य भयं नास्ति सर्वपापात् प्रमुच्यते महापापी यदि पठेन् नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम् ॐ ततः स तुलसीदासा सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीता लक्ष्मण संयुतः रामचन्द्र सहायो मां किं करिष्यत् युजं मम ॐ हनुमानञ्जनी सूनो वायुपुत्रो महाबलः महालाङ्गुलनिक्षेपे निहताखिल राक्षसः श्रीराम हृदयानन्द विपत्तो शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतम् यया जीवित्वा नाद्य ता शक्तिं प्रगटिं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजित्स्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयादुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणतः पुरेत्युप्रेतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्स्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् सद्यान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम् ग्रहभूतार्दिते घोरे रणे राजभयेथवा त्रिवारं पठेन्नाथ शीघ्रं नरो मुच्येत संकटात् यदीयमाश्रितं पदं समस्तपापनाशकं स विष्णुरात्मसत्पदे सुभक्तिमाशु मे दिशेत् यदीयमाश्रितं पदं समस्तविघ्ननाशकं
स विष्णुरात्मसत्पदे सुभक्तिमाशु मे दिशेत्। यदीयमाश्रितं पदं समस्तदुःखनाशकं स विष्णुरात्मसत्पदे सुभक्तिमाशु मे दिशेत्। यदीयमाश्रितं पदं समस्तपुण्यदायकं स विष्णुरात्मसत्पदे सुभक्तिमाशु मे दिशेत्। यदीयमाश्रितं पदं समस्तसौख्यदायकं स विष्णुरात्मसत्पदे सुभक्तिमाशु मे दिशेत्। यदीयमाश्रितं पदं समस्तभाग्यदायकं स विष्णुरात्मसत्पदे सुभक्तिमाशु मे दिशेत्। यदीयमाश्रितं पदं समस्तशास्त्रबोधनं स विष्णुरात्मसत्पदे सुभक्तिमाशु मे दिशेत्। यदीयमाश्रितं पदं समस्तकर्मसिद्धिदं स विष्णुरात्मसत्पदे सुभक्तिमाशु मे दिशेत्। यदीयमाश्रितं पदं समस्तदेवतोषधं स विष्णुरात्मसत्पदे सुभक्तिमाशु मे दिशेत्। यदीयमाश्रितं पदं समस्तसद्विमुक्तिदं स विष्णुरात्मसत्पदे सुभक्तिमाशु मे दिशेत्। यतिः सत्यात्मपदभाग अभवद् विष्णुपादभाग तदुक्तपदभाग यस्तु स भवेद् विष्णुपादभाग। वासुदेवं ऋषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तम् अजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेतारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भपीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिनन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं हिरण्यारेतसंदीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसम्प्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपं रूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णान्तं योगिनं योगरूपिणं ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नामशतं दिव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्व सर्वपापप्रणाशनं यः पठेत प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चन्द्रायन सहस्राणि कन्यादानशतानि च ग्वां लक्षसहस्राणि मुक्तिभागी भवे नरः अश्वमेधासुतं पुण्यं फलं प्राप्नोति मानवः। देवी उवाच
धनदाया महाविद्या कथिता न प्रकाशिता इदानीं श्रोतुमिच्छामि कवचं पूर्वसूचितम्। शिव उवाच शृणु देवी प्रवक्ष्यामि कवचं मन्त्रविग्रहं सारतरं देवी कवचं मन्मुखोदितम्। धनदा कवचस्यास्य कुबेर ऋषिरीरितः पंक्तिश्छन्दो देवता च धनदा सिद्धिदा सदा। धर्मार्थ काम मोक्षेषु विनियोगः प्रकीर्तितः धम बीजं मे शिरः पातु हिम बीज मे ललाटकम्। श्री बीजं मे मुखं पातु रकारं हृदिमेव तु तीकारं पातु जठरं प्रिकारं पृष्ठतोऽवतु। येकारं यङ्योर्युग्मे स्वाकारं पादयोर्युगे शीर्षादिपादपर्यन्तम् आकारं सर्वतोऽवतु। इत्येतत् कथितं कान्ते कवचं सर्वसिद्धिदम्। गुरुभ्यर्च्य विधिवत् कवचं परपठेद्यति शतवर्ष सहस्राणाम पूज्यः फलमाप्नुयात्। गुरुपूजां विना देवी नहि सिद्धिः प्रजायते। गुरुपूजात् परो भूत्वा कवचं परपठेत् ततः सर्वसिद्धियुतो भूत्वा विचरेद् भैरवो यदा। प्रातः काले पठेद्यस्तु मंत्रजाप पुरःसरं सोऽभीष्टुलमाप्नोति सत्यं सत्यं न संशयः। पूजा काले पठेद्यस्तु देवीं ध्यात्वा हृदयम्बुजे षण्मासाभ्यन्तरे सिद्धिर्नात्र कार्यविचारणा। सायंकाले पठेद्यस्तु स शिवो नात्र संशयः। भुजं विलिख्य गुटिकां स्वर्णस्थां धारयद्यदि पुरुषो दक्षिणे बाहो जोषिद्वाम भुजे तथा मा सर्वसिद्धियुति भूत्वा धनवान् पुत्रवान् भवेत्। इदं कवचमज्ञात्वा यो जपेद धनधाम शुभे शस्त्रघातमवाप्नोति सोचिरान् मृत्युमाप्नुयात्। कवचेनावृतो नित्यं यो हि यत्रैव गच्छति तत्रैव स महादेवी सम्पूज्यो नात्र संशयः।